ఇతరేభ్యో నమో విచిన్వతేభ్యో నమో విచిన్వతేభ్యో నమః ఆనిరేహదేభ్యః రాభే అన్నస్పతే రజనీ నలోహిత ఆసం ప్రజానామేకం పశూనాం మా నిర్మాదుర్జనః నిర్జనా మమత ఇమా రుద్రాయ తవ సేవపతిరే శైలీరాయ ప్యవతాయ యాదా మే కజమసి వే కజం గరే
स्वाय मुरुगाय वेकजं मासुखं मेकाय वेद्यैर्यं भसञ्जदामहे सुखं ते पुष्टिप्रदानं मारुकमिवन्दनान् मृत्योर्मुक्षीयकामृतादार्यं भसञ्जदामहे सुखं ते पतिवेदनं मारुकमिवन्दनादितो मुक्षीयमामुदः परिमा च मे प्रतिमा च मे परिमा च मे द्राघिमा च मे मृतं च मे मृतिश्च मे येन कल्पन्तं मा स्त्रियं च मे सता च मे जग च मे धनं च मे विश्वं च मे महश्च मे गीता च मे बोध च मे धातं च मे जगिमानं च मे सूक्तं च मे सुहृदं च मे येन कल्पन्तं मा हृदं च मे मृतं च मे यक्ष्मं च मे नामय च मे ञ्च मे भयं च मे सुखं च मे शयनं च मे सुखश्च मे सुदिनं च मे येन कल्पन्तं मा जन्ता च मे दता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संवि च मे ज्ञात्रं च मे सुश्च मे प्रसुश्च मे शीलं च मे लयश्च मे येन कल्पन्तं मा सं च मे महश्च मे प्रियं च मे लुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे ेन कल्पन्तं मा ऊच मे सूर्यता च मे भयश्च मे रस च मे घृतं च मे मधु च मे सदिश मे सपीदश मे कृष मे पृष मे जैत्रं च मां च मे येन कल्पन्तं मा रैश्च मे हायश्च मे पुष्टं च मे पुष्टिश मे विभुज मे प्रभु च मे पूर्णं च मे पूर्णकरं च मे भुयवं च मे क्षितं च मे नं च मे शुच मे येन कल्पन्तं मा पितं च मे वेद्यं च मे भूतं च मे भव्य च मे सुखं च मे सुख्यं च मर्दं च मर्दिश मे कृतं च मे कृतिश मे मतिश मे सुमतिश मे येन कल्पन्तं मा गृहश्च मे जवाश्च मे माकाश्च मे गिराश्च मे मुखाश्च मे खण्डवाश्च मे प्रियङ्गवश्च मे आश्च मे शा
स्मे मृत्तिका च मे गिरश्च मे पर्वतश्च मे शिखतश्च मे पार्श्वतश्च मे हिरण्यञ्च मे यश मे शमं च मे लोहं च मे शीशं च मे द्रकु च मे येन कृपन्तं मां वृषमापश मे वीरुदसमहोपदश्च मे विषमस्यास्य मे कृशमस्यास्य मे ग्राम्याश्च मे बसव आरण्याश्च मे वितं च मे वृतिश्च मे भूतं च मे भूतिश्च मे येन कृपन्तं मां पशु च मे वसति च मे कर्म च मे सति च मे सव एव सवह्या च मे कतिश्च मे येन कृपन्तं मां विश्वम इन्द्र च मे सोम च मे इन्द्र च मे सविता च मे इन्द्र च मे सरस्वती च मे इन्द्र च मे भूखा च मे इन्द्र च मे बृहस्पति च मे इन्द्र च मे येन कृपन्तं मां मृत च मे इन्द्र च मे वरुण च मे इन्द्र च मे धाता च मे इन्द्र च मे दुष्टा च मे इन्द्र च मे मरुत च मे इन्द्र च मे विश्वे च मे देवा इन्द्र च मे येन कृपन्तं मां पृथिवी च मे इन्द्र च मे अक्षं च मे इन्द्र च मे वृष च मे इन्द्र च मे समर्थ च मे इन्द्र च मे